किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते
हिमकरशीलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशीलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशीलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशीलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशीलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशीलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुकयति सुधाधारशिरस्याः। किरन्ति मङ्गेभ्यः किरणनिकुरं वामृतरसं हृदि त्वामादत्ते हिमकरशीलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव
ज्वरप्लुष्टान्दृष्ट्या सुकयति सुधाधारशिरस्या। किरन्ति मङ्गेभ्यः किरणनिकुरम्बामृतरसम् हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः। ससर्पाणां दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान्दृष्ट्या सुकयति सुधाधारशिरस्या। किरन्ति मङ्गेभ्यः किरणनिकुरम्बामृतरसम् हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः। ससर्पाणां दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान्दृष्ट्या सुकयति सुधाधारशिरस्या। किरन्ति मङ्गेभ्यः किरणनिकुरम्बामृतरसम् हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः। ससर्पाणां दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान्दृष्ट्या सुकयति सुधाधारशिरस्या।